देवीं शुद्धां गुण्यां करोम्यहम् प्रवेशाय लघुसिद्धान्त लघुसिद्धान्तकौमुदीम् सिद्धान्त लघुसिद्धान्तकौमुदीम्। गतकक्षायाम् अस्माभिः द्वन्द्वसमासः पठितः। द्वन्द्वसमासः तत्रापि द्वन्द्वसमासे इतरेतरद्वन्द्वसमासः तस्य बहूनि उदाहरणानि अभ्यस्तानि। अधुना अद्य समाहारद्वन्द्वविषये किञ्चित् पश्यामः। समाहारद्वन्द्वविषयकाः केचन नियमाः सन्ति। मम ध्वनिः आगच्छति वा? आम्। अधुना सम्यक् आगच्छति। इतरेतरसमासः अधीतः, अधुना समाहारद्वन्द्वः अध्येतव्यः। समाहारद्वन्द्वविषयकाः केचन नियमाः सन्ति, तान् अहम् अधुना प्रतिपादयामि। तेषाम् एकवारम् अभ्यासं क्रियते चेत् उचितम्। एकवारं पुनः द्वन्द्वसमासविषयकाः उभयत्रापि उभयपदस्य अर्थस्य प्रधानता भवति इति कृत्वा उभयपदार्थप्रधानः द्वन्द्वः इति नाम। उदाहरणानि बहूनि सन्ति। माता च पिता च उत्तरपदं पुल्लिङ्गमस्ति चेत् तद्वत् रूपं स्थापनीयम्। उत्तरपदस्थः शब्दः यथा चलति, तस्य रूपं यथा चलति, तथा पिता पितरौ इति द्विवचनमस्ति इति कृत्वा माता पितरौ। कृष्णश्च अर्जुनश्च कृष्णार्जुनौ, रामश्च लक्ष्मणश्च भरतश्च शत्रुघ्नश्च बहूनि पदानि सन्ति इति कृत्वा राम लक्ष्मण भरत शत्रुघ्नाः इति अपि दृष्टम्। इतरेतरसमासविषयकाः एते नियमाः सन्ति। तान् नियमान् वयं पठितवन्तः। लघुशब्दः यस्मिन् शब्दे न्यूनातिन्यूनस्वराः सन्ति सः शब्दः पूर्वं प्रयोज्यम्। समस्तपदं नित्यं द्विवचने, नाम इतरेतरसमासे किं भवति, तत्र द्विवचनं भवति अथवा बहुवचनं भवति, तत्तु निश्चयेन भवति एव। इतरेतरद्वन्द्वे समस्तपदस्य लिङ्गम् उत्तरपदानुसारं भवति। उत्तरपदे पुल्लिङ्गः अस्ति चेत् तस्य लिङ्गमपि पुल्लिङ्गं भवति। विग्रहे प्रतिपदं प्रथमा विभक्तिः योजनीया भवति। विग्रहवाक्ये तु रामश्च कृष्णश्च, तत्र चकारः प्रयोक्तव्यः। चकारसहितं किं भवेत्, प्रथमा विभक्ति एव भवेत् इति नियमः। ततः समस्तपदं द्विवचने चेत् प्रतिपदम् एकवचनं भवति। तत्तु प्रसिद्धः नियमः। यथा रामश्च लक्ष्मणश्च, रामः इति सिङ्ग्युलर्, लक्ष्मणः इति सिङ्ग्युलर्, उभौ मिलित्वा तत्र द्विवचनं कर्तुं शक्यते। किन्तु बहुवचने कदाचित् सिङ्ग्युलर् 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 प्लस् बहुवचनम् इति भवितुम् अर्हति, अथवा बहुवचनं बहुवचनं बहुवचनं, देन् अगेन् लास्ट् वुड् बि बहुवचनं। फार् एक्साम्पल्, रामश्च लक्ष्मणश्च भरतश्च शत्रुघ्नश्च राम लक्ष्मण भरत शत्रुघ्नाः इति एकवचनं तत्र भवति, रामश्च लक्ष्मणश्च। किन्तु कदाचित् एवमपि भवितुमर्हति, यथा वृक्षाः च लताः च, अत्र बहुवचनं, तथा अनन्तरम् अपि बहुवचनं कर्तुं शक्यते। इतरेतरद्वन्द्वः यदा क्रियते चेत् तदा लतावृक्षाः इति कर्तुं शक्यम्। Means what I actually wanted to say. So while doing vigraha, we can even that क्षम्यतां, लता वृक्षाः, can we do वृक्षालताः too? कर्तुं शक्यते वृक्षाः लताः च वृक्षालताः, अथवा लताः वृक्षाश्च लता वृक्षाः कर्तुं शक्यते। एते नियमाः इतरेतरद्वन्द्वविषये पठिताः। अधुना पुनः किञ्चित् इतरेतरयोगद्वन्द्वे समस्यमानपदानां प्राधान्यं भवति, एवं च तदनुसारं वचनं भवति। तत्र पदस्य उभयोः अपि तदयोः प्रधानता तत्र तु भवति एव। यथा रामः अपि गच्छति, लक्ष्मणः अपि गच्छति। राम लक्ष्मणौ गच्छतः, नाम किं, रामः यथा गच्छति तथैव लक्ष्मणः अपि गच्छति। तावदेव प्राधान्यं लक्ष्मणस्य कृते अपि। रमा वाण्यौ, रमा च वाणी च इति इतरेतर।
सूर्यचन्द्रमसौ उत्तरपदस्य रूपं यथा प्रचलति तस्य वचनं प्रयोक्तव्यं। यथा चन्द्रमस् शब्दः अस्ति, सः यथा प्रचलति तथा रूपं स्थापनीयं समस्तपदे। सूर्यश्च चन्द्रमाश्च सूर्यचन्द्रमसौ, चन्द्रमाः चन्द्रमसौ चन्द्रमसः एवं प्रचलति इति कृत्वा द्विवचनं तथा स्थापनीयम्। देवश्च मानवश्च दानवश्च इति अपि कर्तुं शक्यं। मया अन्तिमः नियमः सः एव प्रयुक्तः। अयं नियमः समस्तपदं द्विवचने चेत् प्रतिपदं द्विवचनं, किन्तु बहुवचने प्रतिपदम् अर्थानुसारं भवेत्। यदि तत्र बहवः देवाः अपेक्षिताः चेत् देवाश्च मानवाश्च दानवाश्च इति एवं कर्तुं शक्यते। मानवाश्च इति भवेत्, मानवश्च इति कृतं मया। देवाश्च मानवाश्च दानवाश्च बहुवचनमपि विग्रहवाक्ये भवितुम् अर्हति, अथवा देवश्च मानवश्च दानवश्च इति एकवचनमपि विग्रहवाक्ये भवितुम् अर्हति। समस्तपदे तु बहुवचनमेव। सूर्यचन्द्रनक्षत्राणि तथैव अयम् अधीतः पूर्वमेव। एते नियमाः दृष्टाः। ह्रस्वैकारान्तः उकारान्तशब्दः तस्य प्राक्प्रयोगः कर्तव्यः। हरिहरौ मधुघृते इत्यादिकं दृष्टम्। द्वितीयः नियमः अस्ति अल्पस्वरविशिष्टः शब्दः पूर्वं प्रयोज्यम्। यदि तत्र शब्दद्वयम् अस्ति, अल्पः शब्दः यस्मिन् अल्पे नाम स्वराः यदि सन्ति, एकस्मिन् पदे त्रयः स्वराः एकस्मिन् पदे द्वयः एव चेत् स्वरद्वयात्मकं पदं पूर्वं भवेत् इति अर्थः। यथा रामश्च लक्ष्मणश्च रामलक्ष्मणौ, शिवश्च केशवश्च शिवकेशवौ इति। तृतीयः नियमः स्वरादिः अकारान्तः, स्वरादि अपेक्षते अकारान्तः अपेक्षते। यदि कश्चन शब्दः स्वरेण तस्य आदि वर्तते, अकारान्तेन तस्य समाप्तिः अस्ति, तादृशः वर्णः प्राक्प्रयोक्तव्यम्। उदाहरणार्थम् इन्द्रः, अग्निः। अत्र उभयत्र स्वरादिः वर्तते, उभयमपि पदं स्वरादि वर्तते, किन्तु अत्र अकारान्तं किं तद् अन्वेष्टव्यम्। अनन्तरं तस्य पदस्य प्राक्प्रयोगः कर्तव्यः। इन्द्रः अपि स्वरादि, अग्निः अपि स्वरादि, किन्तु इन्द्र एव पदम् अकारान्तम् अस्ति इति कृत्वा तस्य प्राक्प्रयोगः। तथैव इन्द्रश्च चन्द्रश्च सः नियमः। अग्रिमः नियमः भ्रातृषु ज्येष्ठभ्राता पूर्वं प्रयुज्यते। ज्येष्ठक्रमेण यद्यपि तत्र स्वरव्यत्यासः अस्ति, भीम इत्यस्मिन् न्यूनातिन्यूनस्वराः सन्ति, तथापि भीमशब्दः पूर्वं न प्रयोक्तव्यं, यतोहि ज्येष्ठभ्राता क्रमेण तत्र क्रमः अनुसर्तव्यः इति अर्थः। अन्तिमः नियमः, यदि तत्र श्रेष्ठः कश्चन व्यक्तिः अस्ति, तत्र तु साक्षात् श्रेष्ठव्यक्तेः प्राक्प्रयोगः कर्तव्यः। गुरुश्च शिष्यश्च तथा गुरुशिष्यौ इति भवेत्। एते नियमाः इतरेतर समासविषये अस्माभिः अधीताः। अधुना समाहारद्वन्द्वविषयकाः एते नियमाः सन्ति। समाहारद्वन्द्वे तु नित्यम् एकवचनं नपुंसकत्वं च भवति। सरलः नियमः। अत्र सर्वदा भवन्तः एकवचनमेव द्रक्ष्यन्ति, तथा नपुंसकलिङ्गमेव म तस्य पदस्य अन्ते भविष्यति। यथा पाणी इत्युक्ते पाणिः पाणी हस्तद्वयम् इति तस्य अर्थः, द्विवचनम् अस्ति। पाणी च पादौ च, पादौ अपि द्वौ हस्तौ द्वौ पादौ, एतेषां समाहारः यदा क्रियते तदा किं करणीयम्, एकवचनं नपुंसकत्वं भवेत्। तद् उत्तरपदं यद्यपि पुल्लिङ्गे, पादः इति पुल्लिङ्गशब्दः, किन्तु तत्र नपुंसकत्वम् आपतति, पाणिपादम् इति भवति। पाणिपादं। तथैव भेर्यः, भेरी वाद्यविशेषः, पटः वाद्यविशेषः। भेर्यश्च पटहाश्च येषां समाहारः भेरिपटहम् इति भवति। वाद्यविशेषाणां समाहारः। तत्र यत्र वैरत्वं भवति, नित्यवैरत्वं, वैरी ये भवन्ति
अन्येषाम् अथवा अन्योन्यानां तेषामपि अयं समाहारः भवति, समाहारद्वन्द्वः भवति। उदाहरणम् अहि इति सर्पः, नकुल इति मुङ्गुस् इति अर्थः। अहयश्च नकुलाश्च एतेषां सर्वदा वैरं भवति। यत्र वैरत्वं प्रदर्शनीयम्, enemies, they are enemies. So to show that they use samahara dvandva. Ahi nakulam iti. सुखं च दुःखं च तयोः द्वयोः समाहारः, समाहारः नाम समूहः, तत् स्मर्तव्यम्। सुख दुःखे समे कृत्वा, तत्र सुखे तत्र तु अर्थानुसारं पश्यामः। समदुःखे सुखे कृत्वा यदा तत् श्लोकं यदि कदाचित् स्मर्यते चेत् अहं तत्र वदिष्यामि कथम् अयं समासः अस्ति। पुत्राश्च पौत्राश्च, अत्र समाहारार्थे अयम् उदाहरणं प्रदत्तम् अस्ति। एतेषां समाहारः पुत्रपौत्रम् इति कर्तुं शक्यम्। तथैव काकश्च उलुकश्च, काकोलुकं पञ्चतन्त्रमध्ये एकं प्रसिद्धं तन्त्रं काकोलुकम् इति। दासी च दासश्च अथवा दास्यः, दासी दासौ दास्यः, दासाः च एतेषां समाहारः दासी दासं। तत्र दास दासी इति कदापि न भवति, यतोहि सः एकं पर्टिकुलर् गण मध्ये पठितः अयं शब्दः इति कृत्वा दास दासी इति कदापि न, किन्तु दासी दासम् इति एव भवति। तथा अवयवाः समुदाये अन्तर्निहिताः भवन्ति, अतः एकवचनं। यदा समूहः वयं वदामः, यद्यपि तत्र बहुत्वम् अस्ति, किन्तु समूहत्वात् एकवचनम् एव भवति इत्यर्थः। अस्तु, अधुना साक्षात् उदाहरणं प्रति गच्छामः। पुनः किञ्चित् तत्र दृश्यते, एकमेकम् उदाहरणं सम्यक्तया अवगच्छन्तु। यत्र सर्वदा जातवैरम् अस्ति, जन्मजातशत्रुत्वं, जातशत्रुत्वम् इति वदामः। अजातशत्रुः इति प्रसिद्धः शब्दः, नाम यः जन्मतः कस्य वैरत्वमेव न भवति। जातशत्रुत्वं like Ram, Ravan or Duryodhan, Arjun, we cannot take it here. No. यत्र मूषक तथा मार्जारः पश्यन्तु, तेषां Okay, got it. प्रथमं संयोगवशात शत्रुता हुई है, वो यहाँ द्वंद्व समास में नहीं ली जाती। यहाँ जात वैर ही होना चाहिए। मतलब मूषक जब जात वैर को मार, लाइक कुत्ता बिल्ली करेक्ट। हाँ, ओके, गॉट इट। जितने भी शत्रु है, जैसे कि अहि, सर्प और नकुल, उनका शत्रुत्व है। मोर और सांप, मयूर और सांप, उनका शत्रुत्व होता है। और क्या होता है, शिव जी के जितनी भी फैमिली है शिव जी की, उनके सिंह और गाय, उसका तो जात वैर है। हरिण का, सिंह का जात वैर है। वहां उनकी फैमिली में सब एक साथ रहते हैं। जात वैरम यत्र अस्ति तत्र समाहार द्वन्द्वः निश्चयेन कर्तव्यः। यथा मूषकश्च मार्जारश्च, चूहा और बिल्ला और बिल्ली जो भी है, मार्जारी इति अपि कर्तुं शक्यते। मूषकश्च मार्जारी च एतेषां वैरत्वम् अस्ति इति कृत्वा किं कुर्मः, तत्र समाहारद्वन्द्वः कुर्मः। समाहारद्वन्द्वे नियमः कः, समाहारद्वन्द्वः सर्वदा एकवचने नपुंसके च भवति इति अर्थः। इति कृत्वा यद्यपि मार्जारः इति पुल्लिङ्गः शब्दः, मार्जारी इति स्त्रीलिङ्गः शब्दः, किन्तु उत्तरपदस्य अत्र किं लिङ्गं किं वचनं तद् न स्मर्तव्यं, सर्वदा एकवचनं, सर्वदा नपुंसकलिङ्गं कर्तव्यम् इति अर्थः। चेत् मूषकमार्जारम् इति कर्तुं शक्यते। अग्रिमम् उदाहरणं, यत्र शरीरावयवः अस्ति, शरीरस्य अवयवः, तत्रापि समाहारद्वन्द्वः कर्तव्यः। कथं, हस्तौ च पादौ च, हस्तपादम् इति कुर्मः। हस्तौ हस्तद्वयं, पादौ पादद्वयं, तयोः अथवा तेषां, वस्तुतः तेषां समाहारः, एतेषां समाहारः, समूहः
तत्र समूहे समूहार्थे एकवचनं नपुंसकत्वं भवति हस्तपादम् इति सरलः अयं प्रकारः। नित्यसाहचर्यं यत्र भवति नित्यसाहचर्यं तत्रापि एवमेव। कथं तिलाश्च बहवः तिलाः भवन्ति सिसिमि सीड्स्, गुडश्च गुडः इत्युक्ते जागरी तेषां समाहारः लड्डुकानि निर्मीयन्ते खलु तिल के लड्डू उनका हर बार साहचर्य होता है, नित्य साहचर्य होता है, तो उनके योग में समाहार द्वंद्व करते हैं तिलगूढ़म तिलगूढ़म इति तिलाश्च गुडश्च एतेषां समाहारः तिलगूढ़म इति भवति। यत्र सूक्ष्मजीव सर जी परंतु sorry ये मूषक मार्जारम we said, right? So can we flip it and say marjara मूषकम? Is that correct or will that not be acceptable? शक्यते। Okay. Thank you. सूक्ष्मजीवाः तेषां समाहारः यदा क्रियते तैः प्रदत्तं सूत्रेषु यथा अस्ति इति कृत्वा तथा मया उदाहरणानि स्थापितानि। यत्र सूक्ष्मजीवाः तेषां समाहारः समूहार्थे किञ्चित् उच्यते तदा समाहारद्वन्द्वः भवति। यथा यूकाः लिक्षाः च एतासां समाहारः। आङ्ग्लमध्ये अहं यूकाः Lice. This looks like lice. वो जो हेड लाइस होती है ना उस टाइप का लग रहा है ये। ये जो भी अपने जिनके सर पे होते हैं उनके लिए है ना। हाँ, ये यूकाहा is what? Eggs of that lice क्या? I don't know actually the word yuka. Let me search for that. English word I don't know. Likshaha तो I think is lice because it sounds the same and it looks like a lice. हाँ वही दो जो सर में घूमते रहते, सर पे घूमते रहते हो। It must be eggs, sir. You know why? Because you're talking about samahara, so it has to be togetherness with something, right? तो और क्या होगा? मैं एक बार तो भी करके देखता हूँ दुक्षम, उसका यदि शब्द मिल जाए तो मेरे लिए भी अच्छा है। जी जी। लूज एक लिक्ष मतलब लूज लाउज एक्स ऐसा कुछ दिया है उन्होंने। लाउज क्या होता है अभी? लाउस जो है ना, लाइस जो ये हेड लाइस नहीं होती है तो उसका एग्स हो गया ना, यू कहा वही तो। हाँ ओके। तो कहा मतलब वो अर्थ हुआ, यू कहा मतलब ये पहले दिखाया हुआ शायद, पता नहीं, मुझे एक बार हिंदी देखना पड़ेगा उसका। वो बाद में देखिए, अभी देखिए, अभी रहने देते, बाद में देखते हैं, मैं बता दूंगा आपको ग्रुप में। ठीक। नित्य साहचर्यं यत्र भवति तत्र सर्वदा पुनः समाहारः क्रियते। उदाहरणार्थं हरिद्रा हल्दी कुंकुमं च, एतयोः सर्वदा हल्दी कुंकू ऐसे चलता रहता है। नित्य साहचर्य है तो वहां भी हम समाहार द्वंद्व करेंगे, हरिद्रा कुंकुमम इति। अधुना अभ्यासः किञ्चित् कर्तव्यः। वत्स पाणिपादं प्रक्षाल्य आगच्छ इति वाक्यमस्ति। अत्र पाणिपादम् अयम् इतरेतर अस्ति वा अथवा समाहारः अस्ति वा इति अवगन्तव्यम्। So this will be samahara. पाणी च पादौ च। पाणी So samahara. पादौ च पाणिपादं समाहारः, समूहार्थे तत्र एकवचनं भवति। अग्रिमम् उदाहरणमस्ति, अर्थं तु सरलं। पाणिपादं प्रक्षाल्य आगच्छतु नाम हस्तद्वयं प्रक्षालयतु, पादद्वयं प्रक्षालयतु, तत् प्रक्षाल्य आगच्छतु इत्यर्थः।
मानवः तत्र 9, 9, 10, 11, that number I should change. Let me change right now. I was using some another example. Where is that arrow? अस्तु, अग्रिमम् उदाहरणं वदन्तु। Is the Dvandva Samas, Krodha, Dvegah, and Bhayah? Krodhascha, Krodhascha, Bhayascha, मानवः Dvegascha. क्रोधोद्वेग भयैः विमुक्तः भवेत्। मानवः विमुक्तः भवेत्, मुक्तः भवेत्। केभ्यः? एतेभ्यः अथवा एतैः, तृतीया विभक्ति प्रयुक्ता। कुर्वन्तु, तत्र विग्रहवाक्यं वदन्तु। मानवः क्रोधश्च द्वेगश्च भयश्च क्रोधश्च उद्वेगश्च उद्वेगश्च भयश्च भयम् इति नपुंसकलिङ्गशब्दः च भयं च तेषां भयं च तेषां वा समाहार कथं समाहार विषये नियमाः स्मर्तव्याः। के नियमाः? यदा तत्र जातवैरत्वम् अस्ति, अत्र तु क्रोध उद्वेग, तेषां जातवैरत्वं न। एतेषां विमुक्तः भवेत्, एतेषाम् इतरेतर द्वन्द्वः भविष्यति, एतेषां समाहारः न भवितुमर्हति। तस्मात् क्रोधः भिन्नः, उद्वेगः भिन्नः, भयं भिन्नः इति कृत्वा तत्र क्रोधश्च उद्वेगश्च भयं च क्रोधोद्वेगभयानि इति अयं समासः भवति। किम्? इतरेतर। तस्मात् समाहारः न इति चेत् तेषां जातवैरत्वं नास्ति, तेषां साहचर्यमपि सर्वदा न भवति, भवितुमपि अर्हति। समाहारः यदा अपेक्षितः, अर्थानुसारं पुनः पश्यन्तु, यत्र कुत्रचित् साहचर्यं दृश्यते, यत्र क्रोधः भवति, तत्र उद्वेगः भवति, तत्र भयं भवति चेत् समाहारः अपि कर्तुं शक्यं, तत्र चिन्ता नास्ति। किन्तु सर्वदा क्रोधः भिन्नः, उद्वेगः भिन्नः, भयं भिन्नः इति भवति इति कृत्वा तत्र मया किम् इतरेतर उक्तः। अग्रिमः किम्? भीमश्च अर्जुनश्च भीमश्च अर्जुनश्च उभौ अपि, भीमार्जुनौ उभौ अपि शूरौ स्तः। नाम किम्? भीमः अपि अर्जुनः अपि वीरः इति अर्थः। तत्र इतरेतर इति भवति। फलं च पुष्पं च तेषां समाहारः। फलम् एकमेव फलं समर्पयामः, वचने किमर्थं? बहूनि फलानि, बहूनि पुष्पाणि खलु। फलानि पुष्पाणि च। समाहारः क्रियते चेत् तत्र साहचर्यं भवति, यत्र फलं तत्र पुष्पमपि इति कृत्वा तत्र समाहारः फलपुष्पं समर्पयामि। धर्मार्थकाममोक्षाः पुरुषार्थाः। धर्मश्च अर्थश्च कामश्च मोक्षश्च पुरुषार्थाः। यत्र साहचर्यं दर्शनीयं तत्र धर्मार्थकाममोक्षम् इति अपि कर्तुं शक्यते, न शक्यते इति न। यत्र अपेक्षा यदि तथा अस्ति चेत् कर्तुं शक्यम्। अस्तु। So if we say dharmartha kama mokshaha, then it is iterator. But if we say dharmartha kama moksham, then it is what is this? Samahara, right? Okay. Thank you. एकः पर्यायः यत्र एकवचनं भवति समस्तपदे,
चेत् सः समाहारः द्वन्द्वः। यदि तत्र द्विवचनम् अथवा बहुवचनम् अस्ति तत्र तु इतरेतर इति स्मर्तव्यम्। अत्र चैत्रश्च वैशाखश्च समस्तपदम् चैत्र वैशाख चैत्रवैशाख खौ और खम द्वयमस्ति खलु इति कृत्वा द्विवचनं चैत्रवैशाखौ पन्नासिकं like चैत्र चैत्र वैशाखं न तत्र समाहारः किमर्थम्? साहचर्यं यदि दर्शनीयं चेत् समाहारः कर्तुं शक्यं। साहचर्यं भवति वा? न भवति खलु। इति कृत्वा चैत्रश्च वैशाखश्च चैत्रवैशाखौ चित्रं किमर्थम् आगच्छति? गङ्गा च यमुना च अत्र किं गङ्गापि स्वतन्त्रा यमुनापि स्वतन्त्रा इति कृत्वा तत्र किं यमुना यमुने यमुना यमुने गंगा यमुने यमुने गंगा गंगे इति कर्तुं शक्यते वा? No, because Ganga has only two syllables. Yamuna has three. समीचीनं। शिवश्च पार्वती च शिव पार्वती पार्वती नदी नद्यौ पार्वत्यौ नदी नदी पार्वत्यै पार्वत्यौ नदी नद्यौ so पार्वत्यौ right पार्वत्यौ पार्वत्यौ इति भवति। लक्ष्मीश्च नारायणश्च लक्ष्मीनारायण अत्र पुनः यस्मिन् पदे न्यूनानि अथवा न्यूनाः स्वराः तत्पदं पूर्वं तत् स्त्रीलिङ्गे भवेत् वा पुल्लिङ्गे भवेत् तत्र समस्या नास्ति। यथा पश्यन्तु शिवश्च पार्वतीश्च शिव इत्यत्र शिव किमर्थं पूर्वम् इति केचन यदि वदन्ति चेत् तत्र पुरुषप्रधानम् अस्ति इति किमपि न तत्र न्यूनाः स्वराः सन्ति इति वक्तव्यम्। लक्ष्मीश्च नारायणश्च तत्र किं न्यूनत्वं यत्र अस्ति न्यूनस्वरत्वं यत्र अस्ति तत्पदं प्राक् प्रयोक्तव्यम् इति अर्थः। लक्ष्मीश्च इति अधुना घटपट एतेषां सर्वदा समाहारः भवति। यत्र यत्र घटं वदामः पटम् अपि तत्र आनयन्ति वैयाकरणकाः अथवा नैयायिकाः अथवा वेदान्तिनः इति कृत्वा घटश्च पटश्च अनयोः समाहारः घटपटम् इति भवति। समाहारे तु एकवचनं नपुंसकत्वं भवति। अहिः अहिः च नकुलः च अनयोः नित्यदा अहिनकुलम् अहिनकुलं वैरत्वम् अस्ति इति कृत्वा अहिनकुलम् इति। अत्र सूर्यश्च चन्द्रश्च सूर्यचन्द्र चन्द्रम् चन्द्रश्च सूर्यश्च सूर्यश्च किं भवति? समासः इतरेतर वा समाहारः वा? Can we take in समाहार? समाहारः किमर्थं? समाहारः समाहारः कुत्र कुत्र भवति स्मरन्तु। यत्र जातवैरं भवति तत्र यत्र जीवाः सूक्ष्मजीवाः आयान्ति तत्र यत्र जातवैरत्वं सूक्ष्मजीवाः पुनः नित्यं साहचर्यं यदि अस्ति तत्र समाहारः कर्तुं शक्यते। अत्र साहचर्यं भवति वा? यत्र सूर्यः भवति तत्र चन्द्रमा नास्ति। चन्द्रमा इतरेतर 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 द्वन्द्व यथा उक्तं यथा वस्तुतः तथा एकत्रिताः एव भवन्ति किन्तु अत्र समाहारः न शक्यते। अत्र किं कुर्मः? इतरेतर कुर्मः। सूर्यश्च चन्द्रश्च सूर्यचन्द्रौ इति अपि शक्यते। सूर्यश्च चन्द्रसूर्यौ इति अपि शक्यते। किन्तु यदि इन्दु इति शब्दः प्रयुज्यते चेत् किं पदं पूर्वं भवेत्? सूर्यपदं पूर्वं भवेत् वा इन्दुपदं पूर्वं भवेत्? सूर्य इंदु सूर्य सूर्येन्दु No, Indu starts with E, na? Indu, even we start
You have to find out whether that is ending with Oh, sorry. अकारांत Or अकारांत akaranta. सूर्य Sorry. है अकारांत कौन सा Okay. पैटर्न करना चाहिए, ऐसा मेरा क्वेश्चन। वो आंसर बता। सूर्य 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 इज अकारांत पद and Indu is Ukaranta pada. So हाँ, Surya is coming in Purva and Indu is coming in. I had explained another example by saying Hari Harau. What used to happen in that? Hari. Oh, Ending in E. If E or U. So the pada that ends in an E or an U will come first, right? इंदु ये जो शब्द है उसका अंत वो कौन सा है? उकारांत है। उकारांत होने के कारण वो पहले रहेगा, है ना? ये दो पदों में यदि आपको उकारांत या इकारांत कोई पद मिल रहा है ना, वो पहले रहेगा। oh. ठीक है, तो क्या बनेगा? ओके, दूसरा उदाहरण प्रैक्टिस करते, बाद में वो उनका ऊपर लिखूंगा मैं। बालिकाः च बालकाः च किं कर्तुं शक्यते? बालक उभयत्र समानस्वरत्वम् अस्ति, समानस्वराः सन्ति। इतरेतर बालक बालिकाः बालक बालिके बालिकाः sorry. बहुवचनं बालकाश्च बालकबालिकाः इति कर्तुं शक्यते। विपरीतमपि शक्यते, बालिकाश्च बालकाश्च बालिका बालकाः इति तदपि शक्यते। वृक्षाः च लताः च लता लतै लता लतै लता लते लताः. So वृक्षलताः वृक्षलताः पुनः लता वृक्षं वृक्षे वृक्षाणि लता वृक्षाणि वृक्षः पुल्लिङ्गः शब्दः। लता वृक्षः ओके सॉरी वृक्षः लता वृक्षाः वृक्ष इति कर्तव्यम्। अत्र पुनः समाहारं पुनः वदामि, मम अपि अभ्यासः भवति इति कृत्वा। यत्र नित्यं साहचर्यमस्ति तत्र समाहारः, यत्र नित्यं जागरणमस्ति समाहारः, यत्र अवयववाचक शब्दानां समाहारः भवति, समूह पाणिपादं हस्तपादं, तत्र पुनः समाहारः भवति। यत्र नित्यं साहचर्यं भवति तद् मया पूर्वमेव उक्तं खलु, नित्यं साहचर्यं जातवैरत्वम् अवयवत्वं सूक्ष्मजीवाः चेत् अत्र किं सूर्यश्च चन्द्रश्च सूर्यचन्द्रौ बालकाः बालिकाः च बालकबालिकाः वृक्षाः च लताः च वृक्ष। पट भैर्यश्च किस में जाएगा? पटश्च भैर्यश्च उनका नित्य साहचर्य इंस्ट्रूमेंटल, हाँ दोज आर इंस्ट्रूमेंटल इंस्ट्रूमेंट है, इसलिए उनका साहचर्य दिखाने के लिए हम समाहार करते थे। अत्र वदन्तु फलानि पत्राणि पुष्पाणि च। पत्रपुष्पं कर्तुं शक्यते। यदि तत्र इतरेतरत्वं दर्शनीयं तत्र किं भविष्यति? पत्रपुष्पाणि पुष्पपत्राणि उभयता शक्यम्। अर्थानुसारं समासाः अपि कर्तव्याः। तत्र पुष्पाणां कृते अपि तत्र किम् आदरः दातव्यः, पत्राणां कृते अपि आदरः। भगवान् वदति खलु, भवन्तः यदि पत्रमपि दास्यन्ति चेदहम् आनन्देन खादिष्यामि। पत्रं कः खादति? भगवान् खादति। भगवतः कृते सर्वमपि प्रचलति।
पत्रं पुष्पं फलं तोयं तत्र तु भिन्नं भिन्नं वदति भगवान् इतरेतर यो मे भक्त्या प्रयस्यते हा यो मे भक्त्या प्रयस्यति ज्ञानेश्वर महाराजः तस्य बहु सम्यक् तदहं भक्ति प्रहृत्य महाराजः तु उत्तमः श्रेष्ठः भक्तः इति कृत्वा भगवान् भक्तस्य कृते किं करोति सः सम्यक् भाषणं तत्र भाष्यं तत्र लिखति सः वदति पत्रमपि न पत्रस्य सः डेट जिसको हम बोलते हैं क्या बोलते हैं उसको सूखा पत्ता चाहे वो बोलते हैं पत्ता भगवान ने तो गीता में पत्ता कहा लेकिन ज्ञानेश्वर महाराज जी बोलते सूखा भी पत्ता होना तो भी खा लेता है जी चलो आपने इस पे आते हैं कंसाः चमसाः अत्र कंस चमसाः कंस चमसाः और कंसाः तथा चमसाः तेषाम् उत्तरेतर भवति कंस चमसाः इति अग्रिमं मार्जनी सुधाखण्डश्च this will be मार्जनी सुधाखण्डम् समाहारः क्रियते चेत् मार्जनी सुधाखण्डं यदि तत्र साहचर्यम् अस्ति चेत् समाहारः शक्यते यदि भिन्नं कर्तव्यं चेत् सुधाखण्डं सुधा इति भवेत् टू ओके गॉट इट उभयतः अर्थानुसारं कुर्वन्तु समस्या सुधाखण्डं अत्र किं भवेत् परशुरामश्च परशुरामः कार्तिकेय खड्ग कार्तिकेय न कार्तिकेय कार्तिकेय कार्तिकेयश्च कार्तिकेय गणपत्यौ गणपतिः इति शब्दः अस्ति पतिः शब्दः कथं प्रचलति पति अथवा सरलः गणेशः उपयोजयन्ति गणेशः च कार्तिकश्च गणेशश्च कार्तिकश्च समस्तपदं किम् गणेश कार्तिक्यौ कार्तिकौ कार्तिकौ राम usually we say कार्तिकय so कार्तिकयौ कार्तिकेयौ इति भवेत् गणेश कार्तिकेयौ कार्तिकः अपि तस्यैव नाम वा न अस्तु गणेश इतोपि अस्य कृते एकः किमपि नाम अस्ति खलु स्कन्दः स्कन्दः स्कन्दश्च गणेशश्च किं भवेत् स्कन्दगणेशौ स्कन्दगणेशौ समीचीनम् अग्रिमं पशवश्च प्राणयश्च इतरे प्राणी नद्यो It's not a समाह न जातस्य लेकिन हस्ति and सिंह पशुपक्षिणः पशवश्च पक्षिणश्च पशुपक्षिणः अथवा पशवश्च पक्षिणश्च तेषाम् उत्तरेतरसमासः तालः च कुञ्चिका च अत्र this will be sahacharya